ओम श्री गणेशाय नमः। अथ श्री गणपत्यथर्वशीर्षम्। हरिः ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वमवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानि नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री गणेशाष्टोत्तरशतनामस्तोत्रम्। मन्दारमाला शमिकाष्ठजा च यस्यैव देहे भवति प्रमाणं पुष्पं तयोः पत्रयुतं च शूराः सन्त्यज्य दूरं चरत प्रभीताः। दूर्वायुतं विघ्नहरस्य गाथां संगायमानं यदि पापयुक्तं पूजाधिकारं गणनायकस्य सन्त्यज्य दूरं चरतः प्रभीताः। गणेशहेरम्ब गजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ
वदन्तमेवं त्यजता प्रभीतः अनेक विघ्नान्तकवक्रतुण्ड स्वसंज्ञवासी चतुर्भुजेति कवीश देवांस्तकनाशकारिन् वदन्तमेवं त्यजता प्रभीतः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र परेशधरणी धर एकदन्त वदन्तमेवं त्यजता प्रभीतः प्रमोदमोदे तिनरान्तकारे षडुर्मिहन्तर् गजकर्णढुण्डे द्वन्द्वारि सिन्धौ स्थिरभावकारिन् वदन्तमेवं त्यजता प्रभीतः विनायकज्ञानविघात शत्रो पराशरस्य मज विष्णुपुत्र अनादिपूज्य खुग सर्वपूज्य वदन्तमेवं त्यजता प्रभीतः विधेर्जलम्बो दरधूम्रवर्ण मयूरपाले तिमयूरवाहिन् सुरासुरहसे वितपादपद्मां वदन्तमेवं त्यजता प्रभीताः वरिन्महाखूध्वजशूर्पकर्ण शिवाजिसिंहस्थ अनन्तवाह दितौज विघ्नेश्वरशेषनाभे वदन्तमेवं त्यजता प्रभीतः अणोरणीयन् महतो महीयन् रवेर्जयोगे शवरिष्ठराज निदेशमन्त्रे शचशेषपुत्र वदन्तमेवं त्यजता प्रभीतः वरप्रदार्तरी यदि तेश्च सूनो पराशरज्ञा न दतारवक्त्र गुहाग्रज ब्रह्मपपार्श्वपुत्र वदन्तमेवं त्यजता प्रभीतः सिन्धोश्च शत्रो परशुप्रपाणे शमीशपुष्पा प्रियविघ्नहारिन् दूर्वाभरैरर्चितदेव देव वदन्तमेवं त्यजता प्रभीतः धियः प्रदाताश्च समीप्रियेति सुसिद्धिदाताश्च सुशान्तिदातः अमेयमाया मितविक्रमेति वदन्तमेवं त्यजता प्रभीतः द्विधा चतुर्थी प्रियकश्यपाज्य धनप्रद ज्ञानप्रद प्रकाश चिन्तामणे चित्तविहारकारिन् वदन्तमेवं त्यजता प्रभीतः यमस्य शत्रो अभिमानशत्रो विधेर्जहन्तः कपिलस्य सूनो विदेहस्वानन्द अयोगयोग वदन्तमेवं त्यजता प्रभीतः गणस्य शत्रो कमलस्य शत्रो समस्तभावज्ञ च भालचन्द्र अनादिमध्यान्तमय प्रचारिन् वदन्तमेवं त्यजता प्रभीतः विभो जगद्रूप गुणेश भूमन् पुष्टेः पते आखुगतेति बोध करतश्च पातश्च तु संहरेति वदन्तमेवं त्यजता प्रभीताः इदमष्टोत्तरशतं नाम्नां तत् प्रपठन्ति ये शृण्वन्ति ते सुकृता
भीता मा वै प्रवेशनम भुक्ति मुक्ति प्रदम ढूंढेर धन धान्य प्रवर्धनम ब्रह्म भूय करम स्तोत्रम जपतो नित्यमादरात् यत्र कुत्र गणेशस्य चिह्न युक्तानि वै भटाः धामानि तत्र कुरुतां संभीतामा प्रवेशनम तेन संस्थापितः सर्वे स्वस्वकार्येषु सेवकः केशाद्यास्तत्र केयूयं वयं भजत तं सदा एवमुक्त्वा यमः सर्वान् किंकरान् मौनमादधे यामः सर्वे गणेशानं भजते भाव संयुताः इदं शमीभवं पुण्यं माहात्म्यं यः शृणोति चेत् पठते सिद्धिदं तस्य मंदारस्य भविष्यति। अथ श्री ऋणमोचन महागणपति स्तोत्रम् विनियोगः। ओम अस्य श्री ऋणमोचन महागणपति स्तोत्रस्य शुक्राचार्य ऋषिः अनुष्टुप् छन्दः श्री ऋणमोचक महागणपतिर्देवता मम ऋणमोचन महागणपति प्रसाद सिद्ध्यर्थे जपे विनियोगः। रक्तांगं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थम् दोर्भिः पाशाङ्कुशेष्टाभयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभों चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। हरिः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात
सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं स्थिरदेवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री गणेशाष्टोत्तरशतनामस्तोत्रम् मन्दारमाला शमिकाष्ठजा च यस्यैव देहे भवति प्रमाणं पुष्पं तयोः पत्रयुतं च शूराः सन्त्यज्य दूरं चरत प्रभीताः दूर्वायुतं विघ्नहरस्य गाथां संगायमानं यदि पापयुक्तं पूजाधिकारं गणनायकस्य सन्त्यज्य दूरं चरतः प्रभीता गणेशहेरम्ब गजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रियबुद्धिनाथ वदन्तमेवं त्यजता प्रभीतः अनेक विघ्नान्तकवक्रतुण्ड स्वसंज्ञवासी चतुर्भुजेति कवीशदेवान् तकनाशकारिन् वदन्तमेवं त्यजता प्रभीतः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र परेशधरणी धर एकदन्त वदन्तमेवं त्यजता प्रभीतः प्रमोदमोदे तिनरान्तकारे षडुर्मिहन्तर गजकर्णढुण्डे
द्वन्द्वारिसिन्धौ स्थिरभावकारिण वदन्तमेवं त्यजत प्रभीतः विनायकज्ञानविघात शत्रु पराशरस्य मज विष्णुपुत्र अनादिपूज्य खुगसर्वपूज्य वदन्तमेवं त्यजत प्रभीतः विधेर्जलम्बो दरधूम्रवर्ण मयूरपाले तिमयूरवाहिन् सुरासुरहसे वितपादपद्मां वदन्तमेवं त्यजत प्रभीताः वरिन्महाखूध्वजशूर्पकर्ण शिवाजसिंहस्थ अनन्तवाह दितौजविघ्ने स्वरशेषनाभे वदन्तमेवं त्यजत प्रभीतः अणोरणीयन् महतो महीयन् रवेर्जयोगे शवरिष्ठराज निदेशमन्त्रे शचशेषपुत्र वदन्तमेवं त्यजत प्रभीतः वरप्रदार्तरी यदि तेश्च सूनो पराशरज्ञा न दतारवक्त्र गुहाग्रज ब्रह्मपपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीतः सिन्धोश्च शत्रो परशुप्रपाणे शमीशपुष्पा प्रियविघ्नहारिन् दूर्वाभरैरर्चितदेव देव वदन्तमेवं त्यजत प्रभीतः धियः प्रदाताश्च समीप्रियेति सुसिद्धिदाताश्च सुशान्तिदातः अमेयमाया मितविक्रमेति वदन्तमेवं त्यजत प्रभीतः द्विधा चतुर्थी प्रियकश्यपाज्य धनप्रद ज्ञानप्रद प्रकाश चिन्तामणे चित्तविहारकारिन् वदन्तमेवं त्यजत प्रभीतः यमस्य शत्रो अभिमानशत्रो विधेर्जहन्तः कपिलस्य सूनो विदेहस्वानन्द अयोगयोग वदन्तमेवं त्यजत प्रभीतः गणस्य शत्रो कमलस्य शत्रो समस्तभावज्ञ च भालचन्द्र अनादिमध्यान्तमय प्रचारिन् वदन्तमेवं त्यजत प्रभीतः विभो जगद्रूप गुणेश भूमन् पुष्टेः पते आखुगते तिबोध करतश्च पातश्च तु संहरेति वदन्तमेवं त्यजत प्रभीताः इदमष्टोत्तरशतं नाम्नां तत्प्रपठन्ति ये शृण्वन्ति ते सुकुरुता भीता मा वै प्रवेशनं भुक्तिमुक्तिप्रदं ढुण्ढेर् धनधान्य प्रवर्धनं ब्रह्म भूयकरं स्तोत्रं जपतो नित्यमादरात् यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र कुरुतां सम्भीतामा प्रवेशनं तेन संस्थापितः सर्वे स्वस्वकार्येषु सेवकः केशाद्यास्तत्र केयूयं वयं भजत तं सदा एवमुक्त्वा यमः सर्वान् किङ्करान् मौनमादधे यामः सर्वे गणेशानं भजते भावसंयुताः इदं शमीभवं पुण्यं माहात्म्यं यः शृणोति चेत् पठते सिद्धिदं तस्य
मन्दारस्य भविष्यति। अथ श्री ऋणमोचन महागणपतिस्तोत्रम् विनियोगः। ॐ अस्य श्री ऋणमोचन महागणपतिस्तोत्रस्य शुक्राचार्य ऋषिः अनुष्टुप् छन्दः श्री ऋणमोचक महागणपतिर्देवता। मम ऋणमोचन महागणपति प्रसाद सिद्ध्यर्थे जपे विनियोगः। रक्तांगं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थम्। दोर्भिः पाशाङ्कुशेष्टाभयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभों चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः
त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री गणेशाष्टोत्तरशतनामस्तोत्रम् मन्दारमाला शमिकाष्ठजा च यस्यैव देहे भवति प्रमाणम् पुष्पं तयोः पत्रयुतं च शूराः सन्त्यज्य दूरं चरत प्रभीताः दूर्वायुतं विघ्नहरस्य गाथां संगायमानं यदि पापयुक्तं पूजाधिकारं गणनायकस्य सन्त्यज्य दूरं चरतः प्रभीता गणेशहेरम्ब गजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठसिद्धि प्रियबुद्धिनाथ वदन्तमेवं त्यजता प्रभीतः अनेक विघ्नान्तकवक्रतुण्ड स्वसंज्ञवासी चतुर्भुजेति कवीशदेवान्तकनाशकारिन् वदन्तमेवं त्यजता प्रभीतः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र परेशधरणी धर एकदन्त वदन्तमेवं त्यजता प्रभीतः प्रमोदमोदे तिनरान्तकारे षडुर्मिहन्तर् गजकर्णढुण्डे द्वन्द्वारि सिन्धौ स्थिरभावकारिन् वदन्तमेवं त्यजता प्रभीतः विनायक ज्ञान विघात शत्रु पराशरस्य मज विष्णुपुत्र अनादिपूज्य खुग सर्वपूज्य वदन्तमेवं त्यजता प्रभीतः विधेर्जलम्बो दरधूम्रवर्ण मयूरपाले मयूरवाहिन् सुरासुरहसे वितपाद पद्मां वदन्तमेवं
त्यजत प्रभीताः वरिन्महाखूध्वज शूर्पकर्ण शिवाजिसिंहस्थ अनन्तवाह दितौज विघ्नेश्वरशेषनाभे वदन्तमेवं त्यजत प्रभीतः अणोरणीयन् महतो महीयन् रवेर्जयोगे शवरिष्ठराज निदेशमन्त्रे शचशेषपुत्र वदन्तमेवं त्यजत प्रभीतः वरप्रदार्तरी यदि तेश्च सूनो पराशरज्ञा न दतारवक्त्र गुहाग्रज ब्रह्म पपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीतः सिन्धोश्च शत्रो परशुप्रपाणे शमीशपुष्पा प्रियविघ्नहारिन् दूर्वाभरैरर्चितदेव देव वदन्तमेवं त्यजत प्रभीतः धियः प्रदाताश्च समीप्रियेति सुसिद्धिदाताश्च सुशान्तिदातः अमेयमाया मितविक्रमेति वदन्तमेवं त्यजत प्रभीतः द्विधा चतुर्थी प्रियकश्यपाज्य धन प्रद ज्ञान प्रद प्रकाश चिंतामणे चित्त विहारकारिन् वदन्तमेवं त्यजत प्रभीतः यमस्य शत्रो अभिमान शत्रो विधेर्जहन्तः कपिलस्य सूनो विदेह स्वानन्द अयोग योग वदन्तमेवं त्यजत प्रभीतः गणस्य शत्रो कमलस्य शत्रो समस्त भावज्ञ च भालचन्द्र अनादिमध्यान्तमय प्रचारिन् वदन्तमेवं त्यजत प्रभीतः विभो जगद्रूप गुणेश भूमन् पुष्टेः पते आखुगते तिबोध करतश्च पातश्च तु संहरेति वदन्तमेवं त्यजत प्रभीताः इदमष्टोत्तरशतं नाम्नां तत्प्रपठन्ति ये शृण्वन्ति ते सुकुरुता भीता मा वै प्रवेशनं भुक्ति मुक्ति प्रदम ढुंढेर धन धान्य प्रवर्धनम ब्रह्म भूय करम स्तोत्रम जपतो नित्यमादरात् यत्र कुत्र गणेशस्य चिह्न युक्तानि वै भटाः धामानि तत्र कुरुतां संभीता मा प्रवेशनम तेन संस्थापितः सर्वे स्वस्वकार्येषु सेवकः केशाद्यास्तत्र केयूयं वयं भजत तं सदा एवमुक्त्वा यमः सर्वान् किङ्करान् मौनमादधे यामः सर्वे गणेशानं भजते भावसंयुताः इदं शमीभवं पुण्यं माहात्म्यं यः शृणोति चेत् पठते सिद्धिदं तस्य मंदारस्य भविष्यति। अथ श्री ऋणमोचन महागणपति स्तोत्रम् विनियोगः। ओम अस्य श्री ऋणमोचन महागणपति स्तोत्रस्य शुक्राचार्य ऋषिः अनुष्टुप् छन्दः श्री ऋणमोचक महागणपतिर्देवता मम ऋणमोचन महागणपति प्रसाद सिद्ध्यर्थे जपे विनियोगः। रक्तांगं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले
रत्नसिंहासनस्थम् दोर्भिः पाशाङ्कुशेष्टाभयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभों चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणेव ऋणमुक्तो भविष्यति। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री गणेशाष्टोत्तरशतनामस्तोत्रम् मन्दारमाला शमिकाष्ठजा च यस्यैव देहे भवति प्रमाणं पुष्पं तयोः पत्रयुतं च शूराः सन्त्यज्य दूरं
चरत प्रभीता दूर्वायुतम विघ्नहरस्य गाथां संगायमानं यदि पापयुक्तं पूजाधिकारं गणनायकस्य संत्यज्य दूरं चरतः प्रभीता गणेशहेरम्बगजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्तमेवं त्यजता प्रभीतः अनेक विघ्नान्तकवक्रतुण्ड स्वसंज्ञवासी चतुर्भुजेति कवीश देवांस्तकनाशकारिन् वदन्तमेवं त्यजता प्रभीतः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र परेशधरणी धर एकदन्त वदन्तमेवं त्यजता प्रभीतः प्रमोदमोदे तिनरान्तकारे षडुर्मिहन्तर् गजकर्णढुण्डे द्वन्द्वारि सिन्धौ स्थिरभावकारिन् वदन्तमेवं त्यजता प्रभीतः विनायक ज्ञान विघात शत्रु पराशरस्य मज विष्णुपुत्र अनादिपूज्य खुग सर्वपूज्य वदन्तमेवं त्यजता प्रभीतः विधेर्जलम्बो दरधूम्रवर्ण मयूरपाले तिमयूरवाहिन् सुरासुरहसे वितपाद पद्मां वदन्तमेवं त्यजता प्रभीता वरिन्महाखूध्वज शूर्पकर्ण शिवाज सिंहस्थ अनन्तवाह दितौज विघ्नेश्वर शेषनाभे वदन्तमेवं त्यजता प्रभीतः अणोरणीयन् महतो महीयन् रवेर्जयोगे शवरिष्ठराज निदेश मंत्रे शचशेषपुत्र वदन्तमेवं त्यजता प्रभीतः वर प्रदार्तरी यदि तेश्च सूनो पराशरज्ञा नदतार वक्त्र गुहाग्रज ब्रह्म पपार्श्वपुत्र वदन्तमेवं त्यजता प्रभीतः सिन्धोश्च शत्रो परशु प्रपाणे शमीश पुष्प प्रिय विघ्नहारिन् दूर्वा भरेरर्चितदेव देव वदन्तमेवं त्यजता प्रभीतः धियः प्रदाताश्च समीप्रियेति सुसिद्धिदाताश्च सुशान्तिदातः अमेयमाया मितविक्रमेति वदन्तमेवं त्यजता प्रभीतः द्विधा चतुर्थी प्रियकश्यपाज्य धन प्रद ज्ञान प्रद प्रकाश चिंतामणे चित्त विहारकारिन् वदन्तमेवं त्यजता प्रभीतः यमस्य शत्रो अभिमान शत्रो विधेर्जहन्तः कपिलस्य सूनो विदेह स्वानन्द अयोग योग वदन्तमेवं त्यजता प्रभीतः गणस्य शत्रो कमलस्य शत्रो समस्त भावज्ञ च भालचन्द्र
अनादिमध्यान्तमया प्रचारिन् वदन्तमेवं त्यजता प्रभीतः। विभो जगद्रूप गुणेश भूमन् पुष्टेः पते आखुगते तिबोध करतश्च पातश्च तु संहरेति वदन्तमेवं त्यजता प्रभीताः। इदमष्टोत्तरशतं नाम्नां तत्प्रपठन्ति ये शृण्वन्ति ते सुकुरुता भीता मा वै प्रवेशनम्। भुक्ति मुक्ति प्रदम ढूंढेर धन धान्य प्रवर्धनम्। ब्रह्म भूय करम स्तोत्रम जपतो नित्यमादरात्। यत्र कुत्र गणेशस्य चिह्न युक्तानि वै भटाः धामानि तत्र कुरुतां संभीता मा प्रवेशनम्। तेन संस्थापितः सर्वे स्वस्वकार्येषु सेवकाः। केशाद्यास्तत्र केयूयं वयं भजत तं सदा। एवमुक्त्वा यमः सर्वान् किङ्करान् मौनमादधे। यामः सर्वे गणेशानं भजते भावसंयुताः। इदं शमीभवं पुण्यं माहात्म्यं यः शृणोति चेत् पठते सिद्धिदं तस्य मन्दारस्य भविष्यति। अथ श्री ऋणमोचन महागणपति स्तोत्रम् विनियोगः। ओम अस्य श्री ऋणमोचन महागणपति स्तोत्रस्य शुक्राचार्य ऋषिः अनुष्टुप् छन्दः। श्री ऋणमोचक महागणपतिर्देवता। मम ऋणमोचन महागणपति प्रसाद सिद्ध्यर्थे जपे विनियोगः। रक्तांगं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः। क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थम्। दोर्भिः पाशाङ्कुशेष्टाभयधरमतुलं चन्द्रमौलिं त्रिनेत्रम्। ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभों चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति।